श्रीनारायणस्तोत्रम् नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्य भवेसाय शिवाय शिवमूर्तये शिवयोनेः शिवाध्यायी शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिश्रवाय महते ऋतुसंवत्सराय च ऋगजुः सामवक्त्राय अथर्वशीरसे नमः ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्देगाय ताक्षर्याय वराहायैकशृङ्गिणे सिपिविष्टाय सत्याय हरयेथ सिखण्डिने हुतासायध्रवक्त्राय रौद्रानिकाय साधवे सिन्धवे सिन्धुवर्षग्ने देवानां सिन्धवे नमः गुरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राड्डुग्रे संकृत्ये विरजे संभवे भवे वृषाय वृषरूपाय विहवे भूर्भुवाय च दीप्तशिष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येसाय साय। हर येथ शिखण्डिने बहिर्षाय वरिण्याय वशवे विश्ववेधसे किरीटिने शुकेशाय वासुदेवाय सुष्मिने बृहदुकच्च सुशेषणाय युग्मे दुन्दुभये तथा भये सख्याय विभवे भरद्वाजाभयाय भास्करायायाया। च भास्कराय च चन्द्राय पद्मनाभायू पुनर्वशुभ्रतव्याय जीव प्रभाविषा चषत्कारा स्वाहाय स्वाधा निधनाय सामने चजुषे सांने नमः नम श्रीपद्मात्मसदृशे धरणी धारणे सौम्य सौम्यासौम्यस्वू सौम्ये सुमनसे नमः विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः सौम्याय वृषरूपिणे नारायणाय वपुषे पुरुहूताय वर्जिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः अनेत्राय त्रिनेत्राय पिङ्गलाय वडूर्मिणे तपोब्रह्मनिधानाय युगपर्यायणे नमः शरण्याय शरण्याय सप्तेष्टसरणाय सरन्याय। च नमः सर्वभवेशाय भूतभव्य भवाय च पाहि मां देवदेवेस् कौप्यो ज्योषि सनातनः एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिमां सत्त्वं सत्त्वं स्तुत्वात् सत्तमो मे प्रणयशत् नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्य शिवाय शिवमूर्तये शिव हे शिवाध्यायी शिव घोर रूपाय महते युगांत युगाक विश्वाय विश्व विश्वशा महात्मने सहस्रोदर पय सहस्र चहस्रबावे चहस्रवदनाय शुचिश्रवाय महते इतु संवत्सराय च ऋगजुः अथर्वसीरसे अथर्वशीरसे नमः ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्देगाय ताक्षर्याय वराहायैकशृङ्गिणे सिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायध्रवक्त्राय रौद्रानिकाय साधवे सिन्धवे सिन्धुवर्षग्ने देवानां सिन्धवे नमः गुरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राड्डुग्रे सङ्कृत्ये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तशिष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तु साराय वीराय च समाय च जिष्णवे पुहूताय वसिष्ठाय वराय च सत्येसाय सुरेशाय हरेथ शिखण्डिने बहिर्षाय वरिण्याय वशवे विश्ववेधसे किरीटिने केशाय वासुदेवाय शुष्मिणे भये बृहदुक्य सुशेषणा युग्मे दुंदुभ्यायवे भरद्वाजा चंद्राय पद्मनाभाय पद्मनाभायू पुनर्वशुभ्रतव्याय जीव च चषट्कारा स्वाहाय स्वाधा निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः श्रीपद्मायात्मसदृशे धरणिधारणे परे सौम्या सौम्यस्वरूपाय सौम्येषुमनसे नमः विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सु सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः सौम्याय वृषरूपिणे नारायणाय वपुषे पुरुहूताय वर्जिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः अनेत्राय त्रिनेत्राय पिङ्गलाय वडूर्मिणे तपोब्रह्मनिधानाय युगपर्यायणे नमः शरण्याय शरण्याय सप्तेष्टशरणाय सरन्याय। च नमः सर्वभवेशाय भूतभव्य भवाय च पाहि मां देवदेवेस् कौप्यो ज्योषि सनातनः एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिमां सत्त्वं सत्वयं सत्व स्तुत्वात् सप्तमो मे प्रणयशत् नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्य भवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाध्यायी शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिश्रवाय महते ऋतुसंवत्सराय च ऋगजुः सामवक्त्राय अथर्वशीरसे नमः ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्देगाय ताक्षर्याय वराहायैकशृङ्गिणे सिपिविष्टाय सत्याय हरयेथ सिखण्डिने हुतासा योध्रवक्त्राय रौद्रानिकाय साधवे सिन्धवे सिन्धुवर्षग्ने देवानां सिन्धवे नमः गुरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राड्डुग्रे सङ्कृत्ये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्तविराय च अच्युताय तुसाराय वीराय च समाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येसाय सुरेशाय हरयेथ शिखण्डिने बहिर्षाय वरिण्याय वशवे विश्ववेधसे किरीटिने शुकेशाय वासुदेवाय सुष्मिने बृहदुकच्च सुशेषणाय युगमे दुन्दुभये तथा भये सख्याय विभवे भरद्वाजाभयाय च भास्कराय चंद्रा पद्मनाभायिणे पुनर्वशुभ्रतव्याय जीव प्रभाविषा चषट्कारा स्वाहाय स्वाधा निधनाय सामने चजुषे सांनेैलोक्यपतए नम धरणी धारणे परे सौम्या सौम्यस्वरूपाय सौम्येषु सुमनसे नमः विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सु सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः सौम्याय वृषरूपिणे नारायणाय वपुषे पुरोहूताय वर्जिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः अनेत्राय त्रिनेत्राय पिङ्गलाय वडूर्मिणे तपोब्रह्मनिधानाय युगपर्यायणे नमः शरण्याय शरण्याय सक्तेष्टसरणाय च नमः सर्वभवेशाय भूतभव्य भवाय च पाहि मां देवदेवेस् कौप्यो ज्योषि सनातनः एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिमां सत्त्वं सत्त्वं स्तुत्वात् सत्तमो मे प्रणयशत् नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्य भवेशाय शिवाय शिवमूर्तये सिवा शिवयोनेः शिवाध्यायी शिवपूज्यतमाय सिवा च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिश्रवाय महते ऋतुसंवत्सराय च ऋगजुः सामवक्त्राय नमः ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्देगाय ताक्षर्याय वराहायैकश्रृङ्गिणे सिपिविष्टाय सत्याय हरयेथ सिखण्डिने हुतासा योध्रवक्त्राय रौद्रानिकाय साधवे सिन्धवे सिन्धुवर्षग्ने देवानां सिन्धवे नमः गुरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राट्डुग्रे संकृत्ये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तशिष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरेथ शिखण्डिने बहिर्षाय वरेण्याय वशवे विश्ववेधसे किरीटिनेषु केशाय वासुदेवाय सुष्मिणि बृहदुकच्च सुशेषणाय युगमे दुन्दुभये तथा भये सख्याय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वशुभ्रतव्याय जीवप्रभविशाय च वषट्काराय स्वाहाय स्वधाय, स्वधाय। निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः श्रीपद्मायात्मसदृशे धरणि धारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः सु विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः सौम्याय वृषरूपिणे नारायणाय वपुषे पुरुहूताय वर्जिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः अनेत्राय त्रिनेत्राय पिङ्गलाय वडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायणे नमः शरण्याय शरण्याय सप्ततेष्टशरणाय च नमः सर्वभवेशाय भूतभव्य च पाहि मां देवदेवेस् कौप्यो ज्योषि सनातनः एवं गतोऽस्मि शरणम् शरण्यं ब्रह्मयोनिमां सत्वयं सत्त्वं स्तुत्वात् सत्तमो मे प्रणयशत् नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्य शिवाय शिवमूर्तये सीवा शिवयोनेः शिवाध्यायी शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिश्रवाय महते ऋतुसंवत्सराय च ऋगजुः सामवक्त्राय अथर्वशीरसे नमः ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्देगाय ताक्षर्याय वराहायैकशृङ्गिणे सिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुतासायुध्रवक्त्राय रौद्रानिकाय साधवे सिन्धवे सिन्धुवर्षग्ने देवानां सिन्धवे नमः गुरुत्मते त्रिनेमायृषाकृते संकृत्ये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय चीप्तष्टा यज्ञाय स्थिराय स्त्रीय अच्युताय तुसाराय वीराय चम च जिष्णवे पुरहूताय वसीष्ठा वराय चेसा सुरेय हरे येथ शिखंडिने बहिर्षा वरिण् वशवे विश्ववेदसे किरीटिने शुकेशय वासुदेवाय सुणे बृहदुकच्च सुशेषणा युगमे दुन्दु भये तथा भये सख्याय विभवे भरद्वाजा भया चा। चास्कराय चा चंद्रा पद्मनाभायिणे पुनर्वशुभ्रतव्याय जीव च चषट्कारा स्वाहाय स्वाधा निधनायचे सामने त्रैलोक्यपतये नमः श्री पद्मायात्मसदृशे धि धारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः सु विश्वाय च सुविश्वाय धराय च केशवाय सु सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः सौम्याय वृषरूपिणे नारायणाय वपुषे पुरुहूताय वर्जिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः अनेत्राय त्रिनेत्राय पिङ्गलाय वडूर्मिणे तपोब्रह्मनिधानाय युगपर्यायिणे नमः शरण्याय शरण्याय सप्तेष्टसरणाय च नमः सर्व भवेशाय भवाय च पाहि मां देवदेवेस कौप्यो ज्योषि सनातनः एवं गतोऽस्मि शरणं शरण्यं ब्रह्म योनिमां सत्त्व सत्त्वं स्तुत्वत् सत्तमो मे प्रणयशत् इति श्रीमन्महाभारते अनुशासनपर्वणि नारायणस्तोत्रम् नारायणार्पणमस्तु ॐ नारायणाय नमः